ये शास्त्र विधि उत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठात् का कृष्ण सत्वम् आहो जन्ते सात्विकाः देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणान् चान्य यजन्ते तामसाः जनाः अशास्त्र विहितम् घोरम् तप्यन्ते ये तपः जनाः दम्भाहङ्कार संयुक्ताः कामराग बलान्विताः कर्षयन्ताः शरीरस्थं भूतग्रामं अचेतसः च एवन्तः शरीरस्थं तान् विद्धि आसुरने यज्ञाः तपः तथा आदानम् तेषां भेदम् इमं श्रीणु आयुः सत्व बल आरोग्य सुख प्रीति स्याः स्निग्धाः स्थिराः हृद्याः आहाराः सात्विकप्रियाः कट्वमललवणात्युष्ण तीक्ष्ण वृक्ष यात्यामं गतरसं पूतिपर्युषितं च यत् उच्चिष्टम् अपि च अमेध्यं भोजनं तामसम्
Thank you.